भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् समुद्रफसने देवी पर्वतस्थलमण्डले विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। वक्रतुंड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। करग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनम्। गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै శ్రీ గురువే నమః। అయిపోయింది చెప్పేసాం.